नमामि शम्भुं पुरुषं पुराणम्, नमामि सर्वज्ञं पारभावम्, नमामि रुद्रं प्रभुमक्षयं तं, नमामि शर्वं शिरसा नमामि। नमामि देवं परमव्ययन्तं, उमापतिं लोकगुरुं नमामि। नमामि दारिद्र्यविदारणं तं, नमामि रोगापहरं नमामि। नमामि कल्याणं चिन्त्यरूपं, नमामि विश्वोर्ध्वबीजरूपं, नमामि विश्वस्थितिकारणं तं, नमामि संहारकरं नमामि। नमामि गौरीप्रियमव्ययं तं, नमामि नित्यं क्षरमक्षरं तं, नमामि चिद्रूपममेयभावं, त्रिलोचनं तं शिरसा नमामि। नमामि कारुण्यकरं भवस्य भयङ्करं वापि सदा नमामि। नमामि दातारमभीप्सितानां, नमामि सोमेशमुमेशमादौ। नमामि वेदत्रयलोचनं तं, नमामि मूर्तित्रयवर्जितं तं, नमामि पुण्यं सर्वसद्व्यातितं, नमामि तं पापहरं नमामि। नमामि विश्वस्य हिते रतं तं, नमामि रूपापि बहुनि धत्ते, यो विश्वगोप्ता सदसत्प्रणेता, नमामि तं विश्वपतिं नमामि। यज्ञेश्वरं सम्प्रति हव्यकवव्यं, तथा गतिं लोकसदाशिवो यः, आराधितो यश्च ददाति सर्वं, नमामि दानप्रियमिष्टदेवम्। नमामि सोमेश्वरं स्वतन्त्रम्, उमापतिं तं विजयं नमामि। नमामि विघ्नेश्वरनन्दिनाथं, पुत्रप्रियं तं शिरसा नमामि। नमामि देवं भवदुःखशोक विनाशनं चन्द्रधरं नमामि। नमामि गङ्गाधरमीशमीड्यम्, उमाधवं देववरं नमामि। नमाम्यजाधीश पुरन्दरादि सुरासुरैरर्चित पादपद्मम्, नमामि देवी मुखवादनानाम् ईक्षार्थमक्षित्रितयं य ऐच्छत्, पञ्चामृतैर्गन्धसुधूपदीपै विचित्रपुष्पैर्विविधैश्च मन्त्रै अन्नप्रकारैः सकलोपचारै सम्पूजितं सोममहं नमामि। इति श्रीब्रह्मं हा पुराणे शम्भुस्तुतिः सम्पूर्णा। नमामि शम्भुं पुरुषं पुराणं, नमामि सर्वज्ञं पारभावं, नमामि रुद्रं प्रभुमक्षयं तं, नमामि शर्वं शिरसा नमामि। नमामि देवं परमव्ययन्तं, उमापतिं लोकगुरुं नमामि। नमामि दारिद्र्यविदारणं तं, नमामि रोगापहरं नमामि। नमामि कल्याणं चिन्त्यरूपं, नमामि विश्वोर्ध्वबीजरूपं, नमामि विश्वस्थितिकारणं तं, नमामि संहारकरं नमामि। नमामि गौरीप्रियमव्ययं तं, नमामि नित्यं क्षरमक्षरं तं, नमामि चिद्रूपममेयभावम् त्रिलोचनं तं शिरसा नमामि। नमामि कारुण्यकरं भवस्य भयङ्करं वापि सदा नमामि। नमामि दातारमभीप्सितानां नमामि सोमेशमुमेशमादौ। नमामि वेदत्रयलोचनं तं नमामि मूर्तित्रयवर्जितं तं नमामि पुण्यं सर्वसद्व्यातितं नमामि तं पापहरं नमामि। नमामि विश्वस्य हिते रतं तं नमामि रूपापि बहुनि धत्ते यो विश्वगोप्ता सदसत्प्रणेता नमामि तं विश्वपतिं नमामि। यज्ञेश्वरं सम्प्रति हव्यकवव्यं तथा गतिं लोकसदाशिवो यः आराधितो यश्च ददाति सर्वं नमामि दानप्रियमिष्टदेवम्। नमामि सोमेश्वरं स्वतन्त्रम् उमापतिं तं विजयं नमामि। नमामि विघ्नेश्वरनन्दिनाथं पुत्रप्रियं तं शिरसा नमामि। नमामि देवं भवदुःखशोक विनाशनं चन्द्रधरं नमामि। नमामि गङ्गाधरमीशमीड्यम् उमाधवं देववरं नमामि। नमाम्यजाधीश पुरन्दरादि सुरासुरैरर्चितपादपद्मम् नमामि देवी मुखवादनानाम् ईक्षार्थमक्षित्रितयं य ऐच्छत् पञ्चामृतैर्गन्धसुधूपदीपैः विचित्रपुष्पैर्विविधैश्च मन्त्रैः अन्नप्रकारैः सकलोपचारैः सम्पूजितं सोममहं नमामि। इति श्रीब्रह्मं हा पुराणे शम्भुस्तुतिः सम्पूर्णा। नमामि शम्भुं पुरुषं पुराणं नमामि सर्वज्ञं पारभावं नमामि रुद्रं प्रभुमक्षयं तं नमामि शर्वं शिरसा नमामि। नमामि देवं परमव्ययन्तं उमापतिं लोकगुरुं नमामि। नमामि दारिद्र्यविदारणं तं नमामि रोगापहरं नमामि। नमामि कल्याणं चिन्त्यरूपं नमामि विश्वोद्भवबीजरूपं नमामि विश्वस्थितिकारणं तं नमामि संहारकरं नमामि। नमामि गौरीप्रियमव्ययं तं नमामि नित्यं क्षरमक्षरं तं नमामि चिद्रूपममेयभावम् त्रिलोचनं तं शिरसा नमामि। नमामि कारुण्यकरं भवस्य भयङ्करं वापि सदा नमामि। नमामि दातारमभीप्सितानां नमामि सोमेशमुमेशमादौ। नमामि वेदत्रयलोचनं तं नमामि मूर्तित्रयवर्जितं तं नमामि पुण्यं सर्वसद्व्यातितं नमामि तं पापहरं नमामि। नमामि विश्वस्य हिते रतं तं नमामि रूपापि बहुनि धत्ते। यो विश्वगोप्ता सदसत्प्रणेता। नमामि तं विश्वपतिं नमामि। यज्ञेश्वरं सम्प्रति हव्यकवव्यं तथागतिं लोकसदाशिवो यः आराधितो यश्च ददाति सर्वं। नमामि दानप्रियमिष्टदेवं। नमामि सोमेश्वरं स्वतन्त्रम् उमापतिं तं विजयं नमामि। नमामि विघ्नेश्वरनन्दिनाथं पुत्रप्रियं तं शिरसा नमामि। नमामि देवं भवदुःखशोक विनाशनं चन्द्रधरं नमामि। नमामि गङ्गाधरमीशमीड्यम् उमाधवं देववरं नमामि। नमाम्यजाधीश पुरन्दरादि सुरासुरैरर्चितपादपद्मम्। नमामि देवी मुखवादनानाम् ईक्षार्थमक्षित्रितयं य ऐच्छत्। पञ्चामृतैर्गन्धसुधूपदीपैः विचित्रपुष्पैर्विविधैश्च मन्त्रैः अन्नप्रकारैः सकलोपचारैः सम्पूजितं सोममहं नमामि। इति श्रीब्रह्मं हा पुराणे शम्भुस्तुतिः सम्पूर्णा। नमामि शम्भुं पुरुषं पुराणं नमामि सर्वज्ञं पारभावं। नमामि रुद्रं प्रभुमक्षयं तं नमामि शर्वं शिरसा नमामि। नमामि देवं परमव्ययन्तं उमापतिं लोकगुरुं नमामि। नमामि दारिद्र्यविदारणं तं नमामि रोगापहरं नमामि। नमामि कल्याणं चिन्त्यरूपं नमामि विश्वोर्ध्वबीजरूपं। नमामि विश्वस्थितिकारणं तं नमामि संहारकरं नमामि। नमामि गौरीप्रियमव्ययं तं नमामि नित्यं क्षरमक्षरं तं। नमामि चिद्रूपममेयभावं त्रिलोचनं तं शिरसा नमामि। नमामि कारुण्यकरं भवस्य भयङ्करं वापि सदा नमामि। नमामि दातारमभीप्सितानां नमामि सोमेशमुमेशमादौ। नमामि वेदत्रयलोचनं तं नमामि मूर्तित्रयवर्जितं तं। नमामि पुण्यं सर्वसद्व्यातितं नमामि तं पापहरं नमामि। नमामि विश्वस्य हिते रतं तं नमामि रूपापि बहुनि धत्ते यो विश्वगोप्ता सदसत्प्रणेता। नमामि तं विश्वपतिं नमामि। यज्ञेश्वरं सम्प्रति हव्यकवव्यं तथागतिं लोकसदाशिवो यः आराधितो यश्च ददाति सर्वं। नमामि दानप्रियमिष्टदेवं। नमामि सोमेश्वरं स्वतन्त्रम् उमापतिं तं विजयं नमामि। नमामि विघ्नेश्वरनन्दिनाथं पुत्रप्रियं तं शिरसा नमामि। नमामि देवं भवदुःखशोक विनाशनं चन्द्रधरं नमामि। नमामि गङ्गाधरमीशमीड्यम् उमाधवं देववरं नमामि। नमाम्यजाधीश पुरन्दरादि सुरासुरैरर्चित पादपद्मम् नमामि देवी मुखवादनानाम् ईक्षार्थमक्षित्रितयं य ऐच्छत्। पञ्चामृतैर्गन्धसुधूपदीपैः विचित्रपुष्पैर्विविधैश्च मन्त्रैः अन्नप्रकारैः सकलोपचारैः सम्पूजितं सोममहं नमामि। इति श्रीब्रह्मं हा पुराणे शम्भुस्तुतिः सम्पूर्णा। नमामि शम्भुं पुरुषं पुराणं नमामि सर्वज्ञं पारभावं नमामि रुद्रं प्रभुमक्षयं तं नमामि शर्वं शिरसा नमामि। नमामि देवं परमव्ययन्तं उमापतिं लोकगुरुं नमामि। नमामि दारिद्र्यविदारणं तं नमामि रोगापहरं नमामि। नमामि कल्याणं चिन्त्यरूपं नमामि विश्वोर्ध्वबीजरूपं नमामि विश्वस्थितिकारणं तं नमामि संहारकरं नमामि। नमामि गौरीप्रियमव्ययं तं नमामि नित्यं क्षरमक्षरं तं नमामि चिद्रूपममेयभावं त्रिलोचनं तं शिरसा नमामि। नमामि कारुण्यकरं भवस्य भयङ्करं वापि सदा नमामि। नमामि दातारमभीप्सितानां नमामि सोमेशमुमेशमादौ। नमामि वेदत्रयलोचनं तं नमामि मूर्तित्रयवर्जितं तं नमामि पुण्यं सर्वसद्व्यातितं नमामि तं पापहरं नमामि। नमामि विश्वस्य हिते रतं तं नमामि रूपापि बहुनि धत्ते यो विश्वगोप्ता सदसत्प्रणेता नमामि तं विश्वपतिं नमामि। यज्ञेश्वरं सम्प्रति हव्यकवव्यं तथा गतिं लोकसदाशिवो यः आराधितो यश्च ददाति सर्वं नमामि दानप्रियमिष्टदेवं। नमामि सोमेश्वरं स्वतन्त्रं उमापतिं तं विजयं नमामि। नमामि विघ्नेश्वरनन्दिनाथं पुत्रप्रियं तं शिरसा नमामि। नमामि देवं भवदुःखशोक विनाशनं चन्द्रधरं नमामि। नमामि गङ्गाधरमीशमीड्यम् उमाधवं देववरं नमामि। नमाम्यजाधीश पुरन्दरादि सुरासुरैरर्चित पादपद्मम् नमामि देवी मुखवादनानाम् ईक्षार्थमक्षित्रितयं य ऐच्छत्। पञ्चामृतैर्गन्धसुधूपदीपैः विचित्रपुष्पैर्विविधैश्च मन्त्रैः अन्नप्रकारैः सकलोपचारैः सम्पूजितं सोममहं नमामि। इति श्रीब्रह्मं हा पुराणे शम्भुस्तुतिः सम्पूर्णा। शम्भुं पुरुषं पुराणं नमामि सर्वज्ञं पारभावम्। नमामि रुद्रं प्रभुमक्षयं तं नमामि शर्वं शिरसा नमामि। नमामि देवं परमव्ययन्तं उमापतिं लोकगुरुं नमामि। नमामि दारिद्र्यविदारणं तं नमामि रोगापहरं नमामि। नमामि कल्याणं चिन्त्यरूपं नमामि विश्वोद्भवबीजरूपं नमामि विश्वस्थितिकारणं तं नमामि संहारकरं नमामि। नमामि गौरीप्रियमव्ययं तं नमामि नित्यं क्षरमक्षरं तं नमामि चिद्रूपममेयभावं त्रिलोचनं तं शिरसा नमामि। नमामि कारुण्यकरं भवस्य भयङ्करं वापि सदा नमामि। नमामि दातारमभीप्सितानां नमामि सोमेशमुमेशमादौ। नमामि वेदत्रयलोचनं तं नमामि मूर्तित्रयवर्जितं तं नमामि पुण्यं सर्वसद्व्यातितं नमामि तं पापहरं नमामि। नमामि विश्वस्य हिते रतं तं नमामि रूपापि बहुनि धत्ते यो विश्वगोप्ता सदसत्प्रणेता नमामि तं विश्वपतिं नमामि। यज्ञेश्वरं सम्प्रति हव्यकवव्यं तथा गतिं लोकसदाशिवो यः आराधितो यश्च ददाति सर्वं नमामि दानप्रियमिष्टदेवं नमामि सोमेश्वरं स्वतन्त्रं उमापतिं तं विजयं नमामि। नमामि विघ्नेश्वरनन्दिनाथं पुत्रप्रियं तं शिरसा नमामि। नमामि देवं भवदुःखशोक विनाशनं चन्द्रधरं नमामि। नमामि गङ्गाधरमीशमीड्यं उमाधवं देववरं नमामि। नमाम्यजाधीश पुरन्दरादि सुरासुरैरर्चितपादपद्मम् नमामि देवी मुखवादनानाम् ईक्षार्थमक्षित्रितयं य ऐच्छत् पञ्चामृतैर्गन्धसुधूपदीपैः विचित्रपुष्पैर्विविधैश्च मन्त्रैः अन्नप्रकारैः सकलोपचारैः सम्पूजितं सोममहं नमामि। इति श्रीब्रह्मं हा पुराणे शम्भुस्तुतिः सम्पूर्णा। नमामि शम्भुं पुरुषं पुराणं नमामि सर्वज्ञं पारभावं नमामि रुद्रं प्रभुमक्षयं तं नमामि शर्वं शिरसा नमामि। नमामि देवं परमव्ययन्तं उमापतिं लोकगुरुं नमामि। नमामि दारिद्र्यविदारणं तं नमामि रोगापहरं नमामि। नमामि कल्याणं चिन्त्यरूपं नमामि विश्वोद्भवबीजरूपं नमामि विश्वस्थितिकारणं तं नमामि संहारकरं नमामि। नमामि गौरीप्रियमव्ययं तं नमामि नित्यं क्षरमक्षरं तं। नमामि चिद्रूपममेयभावं त्रिलोचनं तं शिरसा नमामि। नमामि कारुण्यकरं भवस्य भयङ्करं वापि सदा नमामि। नमामि दातारमभीप्सितानां नमामि सोमेशमुमेशमादौ। नमामि वेदत्रयलोचनं तं नमामि मूर्तित्रयवर्जितं तं नमामि पुण्यं सर्वसद्व्यातितं नमामि तं पापहरं नमामि। नमामि विश्वस्य हिते रतं तं नमामि रूपापि बहुनि धत्ते यो विश्वगोप्ता सदसत्प्रणेता नमामि तं विश्वपतिं नमामि। यज्ञेश्वरं सम्प्रति हव्यकवव्यं तथा गतिं लोकसदाशिवो यः आराधितो यश्च ददाति सर्वं नमामि दानप्रियमिष्टदेवं नमामि सोमेश्वरं स्वतन्त्रं उमापतिं तं विजयं नमामि। नमामि विघ्नेश्वरनन्दिनाथं पुत्रप्रियं तं शिरसा नमामि। नमामि देवं भवदुःखशोक विनाशनं चन्द्रधरं नमामि। नमामि गङ्गाधरमीशमीड्यं उमाधवं देववरं नमामि। नमाम्यजाधीश पुरन्दरादि सुरासुरैरर्चितपादपद्मम् नमामि देवी मुखवादनानाम् ईक्षार्थमक्षित्रितयं य ऐच्छत् पञ्चामृतैर्गन्धसुधूपदीपैः विचित्रपुष्पैर्विविधैश्च मन्त्रैः अन्नप्रकारैः सकलोपचारैः सम्पूजितं सोममहं नमामि। इति श्रीब्रह्मं हा पुराणे शम्भुस्तुतिः सम्पूर्णा। नमामि शम्भुं पुरुषं पुराणं नमामि सर्वज्ञं पारभावं नमामि रुद्रं प्रभुमक्षयं तं नमामि शर्वं शिरसा नमामि। नमामि देवं परमव्ययन्तं उमापतिं लोकगुरुं नमामि। नमामि दारिद्र्यविदारणं तं नमामि रोगापहरं नमामि। नमामि कल्याणं चिन्त्यरूपं नमामि विश्वोर्ध्वबीजरूपं नमामि विश्वस्थितिकारणं तं नमामि संहारकरं नमामि। नमामि गौरीप्रियमव्ययं तं नमामि नित्यं क्षरमक्षरं तं नमामि चिद्रूपममेयभावं त्रिलोचनं तं शिरसा नमामि। नमामि कारुण्यकरं भवस्य भयङ्करं वापि सदा नमामि। नमामि दातारमभीप्सितानां नमामि सोमेशमुमेशमादौ। नमामि वेदत्रयलोचनं तं नमामि मूर्तित्रयवर्जितं तं नमामि पुण्यं सर्वसद्व्यातितं नमामि तं पापहरं नमामि। नमामि विश्वस्य हिते रतं तं नमामि रूपापि बहुनि धत्ते। यो विश्वगोप्ता सदसत्प्रणेता। नमामि तं विश्वपतिं नमामि। यज्ञेश्वरं सम्प्रति हव्यकवव्यं तथागतिं लोकसदाशिवो यः आराधितो यश्च ददाति सर्वं। नमामि दानप्रियमिष्टदेवं। नमामि सोमेश्वरं स्वतन्त्रम् उमापतिं तं विजयं नमामि। नमामि विघ्नेश्वरनन्दिनाथं पुत्रप्रियं तं शिरसा नमामि। नमामि देवं भवदुःखशोक विनाशनं चन्द्रधरं नमामि। नमामि गङ्गाधरमीशमीड्यम् उमाधवं देववरं नमामि। नमाम्यजाधीश पुरन्दरादि सुरासुरैरर्चित पादपद्मम्। नमामि देवी मुखवादनानाम् ईक्षार्थमक्षित्रितयं य ऐच्छत्। पञ्चामृतैर्गन्धसुधूपदीपैः विचित्रपुष्पैर्विविधैश्च मन्त्रैः अन्नप्रकारैः सकलोपचारैः सम्पूजितं सोममहं नमामि। इति श्रीब्रह्मं हा पुराणे शम्भुस्तुतिः सम्पूर्णा। नमामि शम्भुं पुरुषं पुराणं नमामि सर्वज्ञं पारभावं। नमामि रुद्रं प्रभुमक्षयं तं नमामि शर्वं शिरसा नमामि। नमामि देवं परमव्ययन्तं उमापतिं लोकगुरुं नमामि। नमामि दारिद्र्यविदारणं तं नमामि रोगापहरं नमामि। नमामि कल्याणं चिन्त्यरूपं नमामि विश्वोद्भवबीजरूपं। नमामि विश्वस्थितिकारणं तं नमामि संहारकरं नमामि। नमामि गौरीप्रियमव्ययं तं नमामि नित्यं क्षरमक्षरं तं। नमामि चिद्रूपममेयभावं त्रिलोचनं तं शिरसा नमामि। नमामि कारुण्यकरं भवस्य भयङ्करं वापि सदा नमामि। नमामि दातारमभीप्सितानां नमामि सोमेशमुमेशमादौ। नमामि वेदत्रयलोचनं तं नमामि मूर्तित्रयवर्जितं तं। नमामि पुण्यं सर्वसद्व्यातितं नमामि तं पापहरं नमामि। नमामि विश्वस्य हिते रतं तं नमामि रूपापि बहुनि धत्ते यो विश्वगोप्ता सदसत्प्रणेता। नमामि तं विश्वपतिं नमामि। यज्ञेश्वरं सम्प्रति हव्यकवव्यं तथागतिं लोकसदाशिवो यः आराधितो यश्च ददाति सर्वं। नमामि दानप्रियमिष्टदेवं। नमामि सोमेश्वरं स्वतन्त्रम् उमापतिं तं विजयं नमामि। नमामि विघ्नेश्वरनन्दिनाथं पुत्रप्रियं तं शिरसा नमामि। नमामि देवं भवदुःखशोक विनाशनं चन्द्रधरं नमामि। नमामि गङ्गाधरमीशमीड्यम् उमाधवं देववरं नमामि। नमाम्यजाधीश पुरन्दरादि सुरासुरैर्चर्चित पादपद्मम् नमामि देवी मुखवादनानाम् ईक्षार्थमक्षित्रितयं य ऐच्छत्। पञ्चामृतैर्गन्धसुधूपदीपैः विचित्रपुष्पैर्विविधैश्च मन्त्रैः अन्नप्रकारैः सकलोपचारैः सम्पूजितं सोममहं नमामि। इति श्रीब्रह्मं हा पुराणे शम्भुस्तुतिः सम्पूर्णा। नमामि शम्भुं पुरुषं पुराणं नमामि सर्वज्ञं पारभावं नमामि रुद्रं प्रभुमक्षयं तं नमामि शर्वं शिरसा नमामि। नमामि देवं परमव्ययन्तं उमापतिं लोकगुरुं नमामि। नमामि दारिद्र्यविदारणं तं नमामि रोगापहरं नमामि। नमामि कल्याणं चिन्त्यरूपं नमामि विश्वोद्भवबीजरूपं नमामि विश्वस्थितिकारणं तं नमामि संहारकरं नमामि। नमामि गौरीप्रियमव्ययं तं नमामि नित्यं क्षरमक्षरं तं नमामि चिद्रूपममेयभावं त्रिलोचनं तं शिरसा नमामि। नमामि कारुण्यकरं भवस्य भयङ्करं वापि सदा नमामि। नमामि दातारमभीप्सितानां नमामि सोमेशमुमेशमादौ। नमामि वेदत्रयलोचनं तं नमामि मूर्तित्रयवर्जितं तं नमामि पुण्यं सर्वसद्व्यातितं नमामि तं पापहरं नमामि। नमामि विश्वस्य हिते रतं तं नमामि रूपापि बहुनि धत्ते यो विश्वगोप्ता सदसत्प्रणेता नमामि तं विश्वपतिं नमामि। यज्ञेश्वरं सम्प्रति हव्यकवव्यं तथा गतिं लोकसदाशिवो यः आराधितो यश्च ददाति सर्वं नमामि दानप्रियमिष्टदेवं नमामि सोमेश्वरं स्वतन्त्रं उमापतिं तं विजयं नमामि। नमामि विघ्नेश्वरनन्दिनाथं पुत्रप्रियं तं शिरसा नमामि। नमामि देवं भवदुःखशोक विनाशनं चन्द्रधरं नमामि। नमामि गङ्गाधरमीशमीड्यम् उमाधवं देववरं नमामि। नमाम्यजाधीश पुरन्दरादि सुरासुरैर्चर्चित पादपद्मम् नमामि देवी मुखवादनानाम् ईक्षार्थमक्षित्रितयं य ऐच्छत्। पञ्चामृतैर्गन्धसुधूपदीपैः विचित्रपुष्पैर्विविधैश्च मन्त्रैः अन्नप्रकारैः सकलोपचारैः सम्पूजितं सोममहं नमामि। इति श्रीब्रह्मं हा पुराणे शम्भुस्तुतिः सम्पूर्णा। शम्भुं पुरुषं पुराणं नमामि सर्वज्ञं पारभावम्। नमामि रुद्रं प्रभुमक्षयं तं नमामि शर्वं शिरसा नमामि। नमामि देवं परमव्ययन्तं उमापतिं लोकगुरुं नमामि। नमामि दारिद्र्यविदारणं तं नमामि रोगापहरं नमामि। नमामि कल्याणं चिन्त्यरूपं नमामि विश्वोर्ध्वबीजरूपं नमामि विश्वस्थितिकारणं तं नमामि संहारकरं नमामि। नमामि गौरीप्रियमव्ययं तं नमामि नित्यं क्षरमक्षरं तं नमामि चिद्रूपममेयभावं त्रिलोचनं तं शिरसा नमामि। नमामि कारुण्यकरं भवस्य भयङ्करं वापि सदा नमामि। नमामि दातारमभीप्सितानां नमामि सोमेशमुमेशमादौ। नमामि वेदत्रयलोचनं तं नमामि मूर्तित्रयवर्जितं तं नमामि पुण्यं सर्वसद्व्यातितं नमामि तं पापहरं नमामि। नमामि विश्वस्य हिते रतं तं नमामि रूपापि बहुनि धत्ते यो विश्वगोप्ता सदसत्प्रणेता नमामि तं विश्वपतिं नमामि। यज्ञेश्वरं सम्प्रति हव्यकवव्यं तथा गतिं लोकसदाशिवो यः आराधितो यश्च ददाति सर्वं नमामि दानप्रियमिष्टदेवं नमामि सोमेश्वरं स्वतन्त्रं उमापतिं तं विजयं नमामि। नमामि विघ्नेश्वरनन्दिनाथं पुत्रप्रियं तं शिरसा नमामि। नमामि देवं भवदुःखशोक विनाशनं चन्द्रधरं नमामि। नमामि गङ्गाधरमीशमीड्यं उमाधवं देववरं नमामि। नमाम्यजाधीश पुरन्दरादि सुरासुरैरर्चितपादपद्मम् नमामि देवी मुखवादनानाम् ईक्षार्थमक्षित्रितयं य ऐच्छत् पञ्चामृतैर्गन्धसुधूपदीपैः विचित्रपुष्पैर्विविधैश्च मन्त्रैः अन्नप्रकारैः सकलोपचारैः सम्पूजितं सोममहं नमामि। इति श्रीब्रह्मं हा पुराणे शम्भुस्तुतिः सम्पूर्णा। नमामि शम्भुं पुरुषं पुराणं नमामि सर्वज्ञं पारभावं नमामि रुद्रं प्रभुमक्षयं तं नमामि शर्वं शिरसा नमामि। नमामि देवं परमव्ययन्तं उमापतिं लोकगुरुं नमामि। नमामि दारिद्र्यविदारणं तं नमामि रोगापहरं नमामि। नमामि कल्याणं चिन्त्यरूपं नमामि विश्वोर्ध्वबीजरूपं नमामि विश्वस्थितिकारणं तं नमामि संहारकरं नमामि। नमामि गौरीप्रियमव्ययं तं नमामि नित्यं क्षरमक्षरं तं। नमामि चिद्रूपममेयभावं त्रिलोचनं तं शिरसा नमामि। नमामि कारुण्यकरं भवस्य भयङ्करं वापि सदा नमामि। नमामि दातारमभीप्सितानां नमामि सोमेशमुमेशमादौ। नमामि वेदत्रयलोचनं तं नमामि मूर्तित्रयवर्जितं तं नमामि पुण्यं सर्वसद्व्यातितं नमामि तं पापहरं नमामि। नमामि विश्वस्य हिते रतं तं नमामि रूपापि बहुनि धत्ते यो विश्वगोप्ता सदसत्प्रणेता नमामि तं विश्वपतिं नमामि। यज्ञेश्वरं सम्प्रति हव्यकवव्यं तथा गतिं लोकसदाशिवो यः आराधितो यश्च ददाति सर्वं नमामि दानप्रियमिष्टदेवं। नमामि सोमेश्वरं स्वतन्त्रं उमापतिं तं विजयं नमामि। नमामि विघ्नेश्वरनन्दिनाथं पुत्रप्रियं तं शिरसा नमामि। नमामि देवं भवदुःखशोक विनाशनं चन्द्रधरं नमामि। नमामि गङ्गाधरमीशमीड्यं उमाधवं देववरं नमामि। नमाम्यजाधीश पुरन्दरादि सुरासुरैरर्चितपादपद्मम् नमामि देवी मुखवादनानाम् ईक्षार्थमक्षित्रितयं य ऐच्छत् पञ्चामृतैर्गन्धसुधूपदीपैः विचित्रपुष्पैर्विविधैश्च मन्त्रैः अन्नप्रकारैः सकलोपचारैः सम्पूजितं सोममहं नमामि। इति श्रीब्रह्मं हा पुराणे शम्भुस्तुतिः सम्पूर्णा। नमामि शम्भुं पुरुषं पुराणं नमामि सर्वज्ञं पारभावं नमामि रुद्रं प्रभुमक्षयं तं नमामि शर्वं शिरसा नमामि। नमामि देवं परमव्ययन्तं उमापतिं लोकगुरुं नमामि। नमामि दारिद्र्यविदारणं तं नमामि रोगापहरं नमामि। नमामि कल्याणं चिन्त्यरूपं नमामि विश्वोद्भवबीजरूपं नमामि विश्वस्थितिकारणं तं नमामि संहारकरं नमामि। नमामि गौरीप्रियमव्ययं तं नमामि नित्यं क्षरमक्षरं तं नमामि चिद्रूपममेयभावं त्रिलोचनं तं शिरसा नमामि। नमामि कारुण्यकरं भवस्य भयङ्करं वापि सदा नमामि। नमामि दातारमभीप्सितानां नमामि सोमेशमुमेशमादौ। नमामि वेदत्रयलोचनं तं नमामि मूर्तित्रयवर्जितं तं नमामि पुण्यं सर्वसद्व्यातितं नमामि तं पापहरं नमामि। नमामि विश्वस्य हिते रतं तं नमामि रूपापि बहुनि धत्ते। यो विश्वगोप्ता सदसत्प्रणेता। नमामि तं विश्वपतिं नमामि। यज्ञेश्वरं सम्प्रति हव्यकवव्यं तथागतिं लोकसदाशिवो यः आराधितो यश्च ददाति सर्वं। नमामि दानप्रियमिष्टदेवं। नमामि सोमेश्वरं स्वतन्त्रम् उमापतिं तं विजयं नमामि। नमामि विघ्नेश्वरनन्दिनाथं पुत्रप्रियं तं शिरसा नमामि। नमामि देवं भवदुःखशोक विनाशनं चन्द्रधरं नमामि। नमामि गङ्गाधरमीशमीड्यम् उमाधवं देववरं नमामि। नमाम्यजाधीश पुरन्दरादि सुरासुरैरर्चितपादपद्मम्। नमामि देवी मुखवादनानाम् ईक्षार्थमक्षित्रितयं य ऐच्छत्। पञ्चामृतैर्गन्धसुधूपदीपैः विचित्रपुष्पैर्विविधैश्च मन्त्रैः अन्नप्रकारैः सकलोपचारैः सम्पूजितं सोममहं नमामि। इति श्रीब्रह्मं हा पुराणे शम्भुस्तुतिः सम्पूर्णा। नमामि शम्भुं पुरुषं पुराणं नमामि सर्वज्ञं पारभावं। नमामि रुद्रं प्रभुमक्षयं तं नमामि शर्वं शिरसा नमामि। नमामि देवं परमव्ययन्तं उमापतिं लोकगुरुं नमामि। नमामि दारिद्र्यविदारणं तं नमामि रोगापहरं नमामि। नमामि कल्याणं चिन्त्यरूपं नमामि विश्वोद्भवबीजरूपं। नमामि विश्वस्थितिकारणं तं नमामि संहारकरं नमामि। नमामि गौरीप्रियमव्ययं तं नमामि नित्यं क्षरमक्षरं तं। नमामि चिद्रूपममेयभावं त्रिलोचनं तं शिरसा नमामि। नमामि कारुण्यकरं भवस्य भयङ्करं वापि सदा नमामि। नमामि दातारमभीप्सितानां नमामि सोमेशमुमेशमादौ। नमामि वेदत्रयलोचनं तं नमामि मूर्तित्रयवर्जितं तं। नमामि पुण्यं सर्वसद्व्यातितं नमामि तं पापहरं नमामि। नमामि विश्वस्य हिते रतं तं नमामि रूपापि बहुनि धत्ते। यो विश्वगोप्ता सदसत्प्रणेता नमामि तं विश्वपतिं नमामि। यज्ञेश्वरं सम्प्रति हव्यकवव्यं तथागतिं लोकसदाशिवो यः आराधितो यश्च ददाति सर्वं। नमामि दानप्रियमिष्टदेवं। नमामि सोमेश्वरं स्वतन्त्रम् उमापतिं तं विजयं नमामि। नमामि विघ्नेश्वरनन्दिनाथं पुत्रप्रियं तं शिरसा नमामि। नमामि देवं भवदुःखशोक विनाशनं चन्द्रधरं नमामि। नमामि गङ्गाधरमीशमीड्यम् उमाधवं देववरं नमामि। नमाम्यजाधीश पुरन्दरादि सुरासुरैरर्चित पादपद्मम् नमामि देवी मुखवादनानाम् ईक्षार्थमक्षित्रितयं य ऐच्छत्। पञ्चामृतैर्गन्धसुधूपदीपैः विचित्रपुष्पैर्विविधैश्च मन्त्रैः अन्नप्रकारैः सकलोपचारैः सम्पूजितं सोममहं नमामि। इति श्रीब्रह्मं हा पुराणे शम्भुस्तुतिः सम्पूर्णा। नमामि शम्भुं पुरुषं पुराणं नमामि सर्वज्ञं पारभावं नमामि रुद्रं प्रभुमक्षयं तं नमामि शर्वं शिरसा नमामि। नमामि देवं परमव्ययन्तं उमापतिं लोकगुरुं नमामि। नमामि दारिद्र्यविदारणं तं नमामि रोगापहरं नमामि। नमामि कल्याणं चिन्त्यरूपं नमामि विश्वोर्ध्वबीजरूपं नमामि विश्वस्थितिकारणं तं नमामि संहारकरं नमामि। नमामि गौरीप्रियमव्ययं तं नमामि नित्यं क्षरमक्षरं तं नमामि चिद्रूपममेयभावं त्रिलोचनं तं शिरसा नमामि। नमामि कारुण्यकरं भवस्य भयङ्करं वापि सदा नमामि। नमामि दातारमभीप्सितानां नमामि सोमेशमुमेशमादौ। नमामि वेदत्रयलोचनं तं नमामि मूर्तित्रयवर्जितं तं नमामि पुण्यं सर्वसद्व्यातितं नमामि तं पापहरं नमामि। नमामि विश्वस्य हिते रतं तं नमामि रूपापि बहुनि धत्ते यो विश्वगोप्ता सदसत्प्रणेता नमामि तं विश्वपतिं नमामि। यज्ञेश्वरं सम्प्रति हव्यकवव्यं तथा गतिं लोकसदाशिवो यः आराधितो यश्च ददाति सर्वं नमामि दानप्रियमिष्टदेवं नमामि सोमेश्वरं स्वतन्त्रं उमापतिं तं विजयं नमामि। नमामि विघ्नेश्वरनन्दिनाथं पुत्रप्रियं तं शिरसा नमामि। नमामि देवं भवदुःखशोक विनाशनं चन्द्रधरं नमामि। नमामि गङ्गाधरमीशमीड्यम् उमाधवं देववरं नमामि। नमाम्यजाधीश पुरन्दरादि सुरासुरैरर्चित पादपद्मम् नमामि देवी मुखवादनानाम् ईक्षार्थमक्षित्रितयं य ऐच्छत्। पञ्चामृतैर्गन्धसुधूपदीपैः विचित्रपुष्पैर्विविधैश्च मन्त्रैः अन्नप्रकारैः सकलोपचारैः सम्पूजितं सोममहं नमामि। इति श्रीब्रह्मं हा पुराणे शम्भुस्तुतिः सम्पूर्णा।